शतमिरिच्छतं शतमिन्नन् शतं शतमिन्न इन्नन्विदिन्न शरदः शरदान्विदिन्न शरदाः नु शरदः शरदो नु शरदो अन्त्यन्ते शरदो नु शरदो अन्ते शरदो अन्त्यन्ते शरदः शरदो अन्ते देवादेवा अन्ते शरदः शरदो अन्ते देवाः अन्ते देवादेवा अन्त्यन्ते देवा यत्र यत्र देवा अन्त्यन्ते देवा यत्र देवा यत्र यत्र देवा देवा यत्र न यत्र देवा देवा यत्र यत्र न यत्र यत्र नश्चक्र चक्र न यत्र यत्र नश्चक्र नश्चक्र चक्र नश्चक्र जरसं जरसं चक्र नश्चक्र जरसं चक्र जरसं जरसं चक्र चक्र जरसं तनोना तनोना जरसं चक्र चक्र जरसं तनोना जरसं तनोना तनोना जरसं जरसं तनोना तनोनामिति तनोना पुत्रासो यत्र यत्र पुत्रासः पुत्रासो यत्र पितरः पितरो यत्र पुत्रासः पुत्रासो यत्र पितराः यत्र पितरः पितरो यत्र यत्र पितरो भवन्ति भवन्ति पितरो यत्र यत्र पितरो भवन्ति पितरो भवन्ति भवन्ति पितरः पितरो भवन्ति मामा भवन्ति पितरः पितरो भवन्ति मा भवन्ति मामा भवन्ति भवन्ति मानो नो मा भवन्ति भवन्ति मानाः मानो नो मा मानो मध्या मध्या नो मा मानो मध्या नो मध्या मध्या नो मध्यारी मध्यानो न मध्यारीरिषता मध्यारीरिषतरिषत मध्या मध्यारीरिषता युरायोरिषत मध्या मध्यारीरिषतायोः रीरिषता युरायोरिषतरीरिषता युर्गन्तो गन्तो रायोरिषतरीरिषता युर्गन्तो रिरिषतेति रिरिषता आयुर्गन्धोर्गन्धो रायुरायुर्गन्धो गन्धोरिति गन्धो वेतां ब्रह्मणो भेदा अमृतेनामृतां पुरीं तस्मै ब्रह्मज ब्रह्मज आयुः कीर्तिं प्रजा ददुः फाल्गुणे मासि पूर्णायाम् उत्तरक्षेन्दुवासरे गोविन्दराजो भगवान् प्रादुराशीर्महामुने श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्।
Oh.